श्रीमद्रामायणे आदिकाव्ये किष्किन्धाकाण्डे पञ्चपञ्चाशः सर्गः। श्रुत्वा हनुमतो वाक्यं प्रसृतं धर्मसंहितं स्वामी सत्कारसंयुक्तं अंगदो वाक्यमब्रवीत्। स्थैर्यमात्ममनःशौचम् आनृशंस्यमथार्जवम् विक्रमश्चैव धैर्यं च सुग्रीवेनोपपद्यते। भ्रातुर्ज्येष्ठस्य यो भार्यां जीवतो महिषीं प्रियां धर्मेण मातरं यस्तु स्वीकरोति जुगुप्सितः। कथं स धर्मं जानीते येन भ्रात्रा दुरात्मना युद्धायाभिनियुक्तेन बिलस्य पिहितं मुखम्। सत्यात्पाणिगृहीतश्च कृतकर्मा महायशाः विस्मृतो राघवो येन स कस्य सुकृतं स्मरेत्। लक्ष्मणस्य भयेनेह नाधर्मभयभीरुणा आदिष्टा मार्गितुं सीतां धर्मस्तस्मिन् कथं भवेत्। तस्मिन् पापे कृतघ्ने तु स्मृतिहीने चलात्मने आर्यः को विश्वसेज्जातु तत्कुलीनो विशेषतः। राज्ये पुत्रः प्रतिष्ठाप्यः सगुणो विगुणोऽपि वा कथं शत्रुकुलीनं मां सुग्रीवो जीवयिष्यति। भिन्नमन्त्रोपराद्धश्च भिन्नशक्तिः कथं ह्यहं किष्किन्धां प्राप्य जीवेयम् अनाथ इव दुर्बलः। उपांशुदण्डेन हि मां बन्धनेनोपसादयेत् शठः क्रूरो नृशंसश्च सुग्रीवो राज्यकारणात्। बन्धनाच्चावसादान्मे श्रेयः प्रायोपवेशनम् अनुजानन्तु मां सर्वे गृहं गच्छन्तु वानराः। अहं वः प्रतिजानामि न गमिष्याम्यहं पुरीम् इहैव प्रायमाशिष्ये श्रेयो मरणमेव मे। अभिवादनपूर्वन्तु राघवौ बलशालिनौ अभिवादनपूर्वन्तु राजा कुशलमेव च वाच्यस्तातो यवीयान्मे सुग्रीवो वानरेश्वरः। आरोग्यपूर्वं कुशलं वाच्या मातारुमा च मे मातरं चैव मे ताराम् आश्वासयितुमर्हथा। प्रकृत्या प्रियपुत्रा सानुक्रोशा तपस्विनी विनष्टम्यमां श्रुत्वा व्यक्तं हास्यति जीवितम्। एतावदुक्त्वा वचनं वृद्धांस्तानभिवाद्य च निवेश चाङ्गदो भूमौ
रुदन् दर्भेषु दुर्मुखः तस्य संविशतस्तत्र रुदन्तो वानरर्षभाः नयनेभ्यः प्रमुमुचुः उष्णं वै वारिदुःखिताः सुग्रीवं चैव निन्दन्तः प्रशंसन्तश्च वालिनं परिवार्याङ्गदं सर्वे न्यवसन् प्रायमासितुम् तद्वाक्यं वालिपुत्रस्य विज्ञाय प्लवगर्षभाः उपस्पृश्योदकं सर्वे प्राङ्मुखाः समुपाविशन् दक्षिणाग्रेषु दर्भेषु उदक्तीरं समाश्रिताः मुमूर्षवो हरिश्रेष्ठाः ये तत्क्षममिति स्मः रामस्य वनवासञ्च क्षयं दशरथस्य च जनस्थानवधं चैव जटायुषः हरणं चैव वैदेह्याः वालिनश्च वधं तथा रामकोपं च वदतां हरीणां भयमागतम् स संविशद्भिर्बहुभिः महीधरः महाद्रिकूटप्रतिमैः प्लवङ्गमैः बभूव सन्नादितनिर्दरान्तरः भृशं नदद्भिः जलदैरिवाम्बरम् इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 55 सर्गः।